मुकुंदमाला स्तोत्रम् श्री घुष्यते यस्य नगरे रंगयात्रा दिने दिने तमहं शिरसा वंदे राजानं कुलशेखरम् श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुंठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुंदा जयतु जयतु देवो देवकी नंदनोयम् जयतु जयतु कृष्णो वृष्णिवंश प्रदीपः जयतु जयतु मेघश्यामल कोमलांगः जयतु जयतु पृथ्वी भारनाशो मुकुंदः मुकुंद मूर्धना प्रणिपत्ययाचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुंभीपाकं गुरुमपि हरे नारकं नापनेतुं रम्या रामा मृदुतनुलता नंदनेनापि रन्तुं भावे भावे हृदय भवने भावयेयं भवन्तं नास्था धर्मेन वसुनिचये नैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत्प्रार्थ्यं मम बहुमतं जन्म जन्मांतरेपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम् अवधीरित शारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजम् नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम् करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीचिव्याकुले गाधमार्गे हरिसरसि विगाह्यापीय तेजोजलौघम् भवमरुपरिखिन्नः खेदमद्यत्यजामि सरसिजनयने सशङ्खचक्रे मुरभिधिमा विरमस्व चित्तरन्तुं सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्चिरं यातनाः नामेनः प्रभवन्ति पापरीपवः स्वामेननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम्
लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणां भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मगाः कातरत्वम् सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधि निषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले दारावर्ते तनय सहजग्राह संघाकुले च संसाराख्ये महति जलधौ मज्जतां नस्त्रिधामन् पादां भोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीण पुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यान जातम् मा स्मार्षं माधव त्वामपि भुवनपते चेतसा पह्नुवानान् मा भूवं त्वत्सपर्याव्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु कृष्णं लोकयलोचनद्वयहरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाथोक्षजम् हे लोकाश्रुणुत प्रसूतिमरणव्याधेश्चिकित्सामिमां योगज्ञाः समुदहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयताम् तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हेमर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरणु पयांसि कणिकाः फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रारुद्रपितामहप्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र सतावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोत्कीर्णबाष्पाम्बुना
नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम्। हे गोपालक, हे कृपाजलनिधे, हे सिंधुकन्यापते, हे कंसांतक, हे गजेन्द्रकरुणापारेण, हे माधवा, हे रामानुज, हे जगत्रय गुरु, हे पुंडरीकाक्षमां, हे गोपी जननाथ, पालय परं जानामि न त्वां विना। भक्तापाय भुजंग गारुडमणिस्त्रैलोक्य रक्षामणिः, गोपी लोचन चातकाम्बुदमणि सौंदर्य मुद्रामणिः, यः कांतामणि रुक्मिणी घनकुच द्वंद्वैक भूषामणिः, श्रेयो देव शिखामणिर्दिशतु नो गोपाल चूडामणिः, शत्रुच्छेदैक मंत्रम् सकलमुपनिषद्वाक्य संपूज्य मंत्रम् संसारोत्तार मंत्रम् समुपचित तमः संघ निर्याण मंत्रम् सर्वैश्वर्यैक मंत्रम् व्यसन भुजग संदष्ट संत्राण मंत्रम् जिह्वे श्रीकृष्ण मंत्रम् जप जप सततम् जन्म साफल्य मंत्रम्। व्यामोह प्रशमौषधम् मुनि मनोवृत्ति प्रवृत्त्यौषधम् दैत्येन्द्राप्तिकरौषधम् त्रिभुवनी संजीवनैकौषधम् भक्त्यात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयःप्राप्तिकरौषधम् पिब मनः श्रीकृष्ण दिव्यौषधम्। आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् मेदश्चेदफलानि पूर्तविधयः सर्वे हुतं भस्मनि, तीर्थानामवगाहनानि च गजस्नानं विना यत्पदद्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः। श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि, हानः पूर्वं वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम्। मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीय मदनुग्रह एष एव, तद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथ। नाथेन पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा, सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति। यं कञ्चित् पुरुषाधमं कतिपय ग्रामेशमल्पार्थदं सेवायै मृगयामहे नरमहो मूकावराकावयम्। मदनपरिहरस्थितिं मदीये मनसि मुकुन्द पदारविन्दधाम्नि, हरनयन कृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः। तत्त्वं ब्रुवाणानि परं परस्मात्
मथुक्षरन्ति वसतां फलानि प्रावर्तय प्राञ्जलि रश्मि जिह्वे नामानि नारायण गोचराणि इदं शरीरं परिणाम पेशलं पतत्यवश्यं श्लथसन्धिजच्छरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब दारावाराकरवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवकीते माता मित्रं बलरिपुसुतस्त्वय्यतोऽन्यं न जाने कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तुभ्यं नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वम् संसारसागर निमग्नमनन्तदीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायण पादपङ्कजम् करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलं स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेवा श्रीकृष्ण भक्त प्रिय चक्रपाणे श्री पद्मनाभाच्युत कैटभारे श्री राम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति वक्तुं समर्थोपि न वक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां च वैष्णवीम् क्षीरसागरतरङ्गशीकरासारतारकितचारुमूर्तये भोगि भोगशयनीयशायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रौ द्विजन्मपदपद्मशरावभूतां तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण कुम्भे पुनर्वसौ जातं केरले चोळपट्टणे कौस्तुभांशं धराधीशं कुलशेखरमाश्रये मुकुन्दमाला सम्पूर्णा